श्री सीतारामचंद्राभ्याम नमः। श्रीमद्वाल्मीकि रामायणं बालकांडं 270तमः सर्गः। तमुक्तवन्तं वैदेहं विश्वामित्रो महामुनिः उवाच वचनं वीरं वसिष्ठसहितो नृपम् अचिन्त्यान्यप्रमेयाणि कुलानि नरपुङ्गव इक्ष्वाकूणां विदेहानां नैषां तुल्योऽस्ति कश्चन सदृशो धर्मसम्बन्धः सदृशो रूपसम्पदा रामलक्ष्मणयो राजन् सीता चोर्मिलया सह वक्तव्यं च नरश्रेष्ठ श्रूयतां वचनं मम भ्रातायवीयान् धर्मज्ञ एष राजा कुशध्वजः अस्य धर्मात्मनो राजन् रूपेण प्रतिमं भुवि सुताद्वयं नरश्रेष्ठ पत्न्यर्थं वरयामहे भरतस्य कुमारस्य शत्रुघ्नस्य च धीमतः वरयेते सुते राजंस्तयोरर्थे महात्मनोः पुत्रा दशरथस्य मे रूपयौवनशालिनः लोकपाल समाः सर्वे देवतुल्य पराक्रमाः उभयोरपि राजेन्द्र सम्बन्धेनानुबध्यताम् इक्ष्वाकुकुलमव्यग्रं भवतः पुण्यकर्मणः विश्वामित्रवचः श्रुत्वा वसिष्ठस्य मते तदा जनकः प्राञ्जलिर्वाक्यम् उवाच मुनिपुङ्गवौ कुलं धन्यम् इदं मन्ये येषां तौ मुनिपुङ्गवौ सदृशं कुलसम्बन्धं यदा ज्ञापयतः स्वयम् एवं भवतु भद्रं वः कुशध्वज सुते इमे पत्न्यौ भजेतां सहितौ शत्रुघ्न भरतावुभौ एकाह्न राजपुत्रीणां चतुसॄणां महामुने पाणिन् गृह्णन्तु चत्वारो राजपुत्रा महाबलाः उत्तरे दिवसे ब्रह्मन् फल्गुनीभ्यां मनीषिणः वैवाहिकं प्रशंसन्ति भगो यत्र प्रजापतिः एवमुक्त्वा वचः सौम्यं प्रत्युत्थाय कृताञ्जलिः उभौ मुनिवरौ राजा जनको वाक्यम् अब्रवीत् परो धर्मः कृतो मह्यं शिष्योऽस्मि भवतोस्तथा इमान्यासनमुख्यानि आस्यतां मुनिपुङ्गवौ यथा दशरथस्येयं तथा योध्यापुरी मम प्रभुत्वेनास्ति सन्देहो यथार्हं कर्तुमर्हथ तथा ब्रुवति वैदेहे जनके रघुनन्दनः राजा दशरथो हृष्टः प्रत्युवाच महीपतिं युवाम संख्येयगुणौ भ्रातरौ मिथिलेश्वरौ ऋषयो राजसंघाश्च भवत्यामभिपूजिताः स्वस्ति प्राप्नुहि भद्रं ते गमिष्यामः स्वमालयम्
श्राद्धकर्माणि विधिवत् विधास्य इति चाब्रवीत्। तमापृष्ट्वा नरपतिं राजा दशरथस्तदा मुनीन्द्रौ तौ पुरस्कृत्य जगामाशु महायशाः। स गत्वा निलयं राजा श्राद्धं कृत्वा विधानतः प्रभाते काल्यमुत्थाय चक्रे गोदानमुत्तमं गवां शतसहस्रं च ब्राह्मणेभ्यो नराधिपः। एकैकशो ददौ राजा पुत्रानुद्दिश्य धर्मतः। सुवर्णशृङ्ग्यः सम्पन्नाः सवत्साः कांस्यदोहनाः गवां शतसहस्राणि चत्वारि पुरुषर्षभः। वित्तमन्याच्च सुबहु द्विजेभ्यो रघुनन्दनः ददौ गोदानमुद्दिश्य पुत्राणां पुत्रवत्सलः। ससुतैः कृतगोदानैः वृतः संनृपतिस्तदा लोकपालैरिवा भाते वृतः सौम्यः प्रजापतिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 270तमः सर्गः।